सुप्रभातं मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च सुधर्मां कृतं सम्प्रति सुधर्म श्रूयन्त भारतस्य 90 सैनिकाः प्रत्यागताः मालदीव्स् भारतं स्वसर्वसैनिकान् मालद्वीपम् उदायात् प्रति स्व्यकरोत् इति मालदीव्स् सर्वकारः अकथयत् भारतेन सह संबंधे शिथिलिते मालदीव्स अध्यक्ष मोहम्मद मुइजुः स्वदेशात् भारतीय सैन्यस्य कर्मकरान् संपूर्णतया प्रतिस्वीकर्तुं मे 10 पर्यन्तम् अवकाशं प्रादात्। एतदनुसारं 90 सैनिकाः भारतं प्रति आगच्छन्। अंतिम गणं शुक्रवासरे प्रेषितवन्तः इति असूचयत्। भारतेन मालदीव्स् कृते दत्तानि उद्वाटिकाद्वयस्य डार्नियर विमानानां निर्वहणाय केचन भारतीय कर्मकराः मालद्वीप समुदायम् आगताः। प्रवासविषये भारत मालदीव्स् मध्ये संघर्षः प्रचलन् आसीत्। श्रोतारः अग्रेसरामः। प्यालेस्तीन देशाय विश्व संस्था सदस्यत्वं विश्व संस्था इस्रेल देशेन आक्रमण प्राप्ताय प्यालेस्तीन देशाय विश्व संस्थायाः सदस्यत्वं प्रदातव्यमिति निर्णयं भारतम् अन्वमोदत। विश्व संस्थायाः सामान्य सभायाः 100 देशानां मध्ये भारत राष्ट्रं संयोज्य 43% देशाः निर्णयस्य परतया 25 देशाः निर्णयस्य विरुद्धं मतानि प्रादुः। रमजान संदर्भे संघर्षो मास्तु। नवदेहली इस्रेल हमास संघर्षं स्थगयितुं स्वेन कृते परिश्रम विषये भारतस्य प्रधानी शुक्रवासरे अकथयत्। दूरदर्शनस्य संदर्शने प्रधाने कनिष्ठपक्षं रमजान पर्वणः संदर्भे वा युद्धं स्थगयन्तु इति अहम् इस्रेल प्रशासनाय विज्ञापनं कृतवान् इति असूचयत्। प्यालेस्तीन इस्लामिक देश इति अत्र लक्ष्यार्हः विषयः। बीजापुर छत्तीसगढ़े नक्सल निग्रहणाय शपथं कृतवत् भद्रता दलं शुक्रवासरे 12 नक्सलान् अहनत्। 12 नक्सलानां हत्या। बीजापुर छत्तीसगढ़े नक्सल निग्रहणाय शपथं कृतवत् भद्रता दलं शुक्रवासरे 12 नक्सलान् अहनत्। एतेन बस्तर नक्सल वलये भद्रता दलाय एतस्य वर्षस्य चतुर्मासवधौषधं नक्सलाः चतुर्मासवधौषधं नक्सलाः बलीभूताः। बीजापुर मण्डलस्य गंगलूरु आरक्षक स्थानस्य व्याप्तो पीडिया ग्रामे भद्रता दलं नक्सल निग्रहाय अगच्छत्। तदा उभयोर्मध्ये गोलकास्त्र संघर्षो भूत्वा 12 नक्सलाः हताः। नक्सलानां शस्त्रास्त्राणि वशीकृतानि। श्रोतारः अग्रेसरामः। ग्रंथ लोकार्पितः मैसूरु अत्रत्य मैसूरु महाराज संस्कृत महापाठशालायाः आगम वेदशास्त्रस्य सहायक प्राध्यापकेन विदुषा केवे सुमन्तेन आगमाध्यायिनां उपयोगाय सर्वागम वेदमन्त्राः संकलिताः। एतं ग्रन्थं नगरस्य श्री परकालमठाधीशाः श्री स्वामिनः श्री लक्ष्मी हयग्रीवस्य एतस्य ग्रन्थस्य सदुपयोगं कुर्वन्तु। श्रीमदभिनव वागीश ब्रह्मतंत्र स्वतंत्र परकाल सन्निधौ लोकार्पणं कृत्वा आगामाध्यायिनो इति आशिषा अनुग्रहम् अकुर्वन्। श्रोतारः अग्रे पश्यामः। गौरचण्डवातेन लडाखाकाशः प्रकाशितः। लद्दाख अत्र तीव्र भू चण्डवातेन दुर्लभाः उषः किरणाः निर्बाधेन आकाशस्य दृश्यं मनोहरं सुन्दरं च आसीत्। शक्तिशालयुत चण्डवातः भूमिं घट्टितः। एतेन दुष्प्रति दीपवीक्षणम् आकाशे गोचरितम्।
विंशतिवर्षेभ्यः पर्यन्तं शक्तियुत चण्डवातेन विनिर्मिताः उषः किरणाः लद्दाख प्रान्ते मध्यलम्बरेखायां गोचरिताः। एतद् मनोहरयुतम् अद्भुतं दृश्यम् अद्भुत दृश्यं विस्मययुत दृश्यं जनाः अवैक्षन्त विज्ञानिनां चिन्तनीयोऽयं विषयः। जलाशयेषु 15% जलमात्रं नवदेहले कर्णाटक प्रान्तं संयोज्य दक्षिण भारतस्य राज्येषु जलाभावः तीव्रतया सञ्जातः। एतत् सन्दर्भेव केन्द्रजलायोगः दक्षिण भारतस्य जलाशयेषु 15% जलमात्रस्य 15% जलमात्रस्य संयोगोऽस्ति। गत 10 वर्षाणाम् अपेक्षया अस्मिन् वर्षे जलप्रमाणं बहु कनिष्ठतम स्तरं प्राप्नोत् इति आतङ्को सञ्जातः। गत सप्ताहे प्रकाशिते वृत्ते दक्षिण भारतस्य जलाशयेषु 16% प्रमाणे जलमस्ति इति सूचितम् आसीत्। अतः पूर्वतने सप्ताहे 17% पर्यन्तं जलम् आसीत्। इदानीं पुनश्च जलप्रमाणे अवनतिः सञ्जाता इति केन्द्रजलायोगः असूचयत्। अग्रे पठामः। रविचन्द्रयोः चित्रग्रहणम् इस्लामाबाद। चीनादेशस्य चन्द्र योजनायाः भागरूपेण उड्डयनं कृतं। पाकिस्तानस्य ऑर्बिटर कतिपयेषु दिनेषु एव चन्द्रसूर्ययोः प्रथमचित्रं यशस्वितया स्वीकरोत्। चीनादेशस्य चांग ईशाड योजनायाः भागरूपेण तेन सह गतवान् लघु उपग्रह एक्ट्यूब एतत् चित्रं प्रायशयत्। एषा गगननौका मे 3 दिनाङ्के शुक्रवासरे चीनादेशस्य उड्डयन केन्द्रतः उड्डायिता आसीत्। चीनाया राष्ट्रीय बाह्याकाश संस्था एषा योजना यशस्विनी जाता इति चित्रं प्राकाशयत्। यत् पाकिस्तानस्य बाह्याकाश संस्था सुपार्को अवदत्। मे 8 दिनाङ्के मध्याह्ने प्रायः सपादेकवादने समये पाकिस्तानस्य क्यूबस्याट् पेलोड चन्द्रकक्षायां पृथक् भूय चित्राणि प्रेषयत् इति अवदत्। श्रोतारः अग्रे पठामः। कर्णाटके 50-200 kg सुवर्ण विक्रयणं। बेंगलुरु अक्षय तृतीया दिने शुक्रवासरे कर्णाटक राज्ये आहत्य 50-200 kg अधिकं स्वर्णं 90 kg रजतं च विक्रीतम्। आहत्य सहस्रकोट्यधिक रूप्यकाणां व्यवहारः एकस्मिन् दिने एव अभवत्। गतवर्षापेक्षया 18% अधिकं विक्रयणं सञ्जातम् इति कर्णाटक राज्यस्य आभरण वणिक् संघो सूचयत्। आराष्ट्रं स्वर्ण आभरणापणानि अधिकजनाः समागताः। रात्रौ 11 वादनपर्यन्तं वाणिज्यं प्राचलत्। श्रोतारः पश्यामः अग्रिमं समाचारम्। प्रत्यङ्गुलमपि भारतराष्ट्रस्य खूंटी झारखंड पाकिस्तानेन आक्रान्तस्य काश्मीरस्य प्रत्येकं भागोऽपि भारतस्य एतं कोऽपि अपहर्तुं न शक्नोति इति केन्द्र गृह सचिव अमित शाह अगर्जत्। भारतीय जनता पक्षस्य निर्वाचन सभायां भाषमाणः शाह इंडिया कूटस्य नायकाः पाकिस्तानं समाद्रियात् इति वदन्ति। परमहं कांग्रेस इंडी मैत्रिकूटं सूचयामि यत् पीओके भारतेन सम्बद्धं तत् कोऽपि आक्रष्टुं वा अपहर्तुं वा न शक्नोति इति अवदत्। देवालयस्य मार्गनिर्माणाय स्वभूमिदानं। श्रीनगरं देवालयं स्वभूमिं दानरूपेण दत्तवन्तो मुस्लिम सहोदरो एतेन धार्मिक सामरस्य सन्देशं प्रसारतां। 500 वर्षेभ्योऽपि पुरातन देवालयस्य कोटिरूप्यात्मकं मार्गनिर्माणाय जम्मू काश्मीरस्य रियासी मंडलस्य निवासिनो गुलाम रसूल तथा गुलाम मोहम्मद सुदरो स्वभूमिदानेन देवालयस्योपरि अभिमानं प्रकटितवन्तौ। रियासी मंडलस्य कौंसीपट्टा ग्रामस्य गुप्तकास्य गौरीशंकर देवालयाय 12 मीटर तथा शतपादयुत विशाल मार्ग निर्माणं प्रचलत् वर्तते। एतं विषयमधिकृत्य
अधिकारी इतः पूर्वं देवालयस्य जीर्णोद्धाराय सिद्धता प्राचलन्। देवालयाय सम्यक् मार्ग एव न आसीत्, अतः तौ सहोदरौ भूमिदानम् अकुरुताम्। भूम्याः आधारपत्रम् अदात् इति असूचयत्। श्रोतारः अग्रे तरा। सौर विद्युत निर्माणे विश्वे तृतीयं भारतं। नवदेहली सौर विद्युतो निर्माणे भारतं त्रयोविंशत्यधिक-द्विसहस्रतमे वर्षे जापान देशं पृष्ठतः कृत्वा विश्वे तृतीयस्थानम् आरोहत्। एम्बर संस्था सद्यः काले विश्वविद्युद्दर्शनं चतुर्विंशत्यधिक-द्विसहस्र प्राकटयत्। त्रयोविंशत्यधिक-द्विसहस्रतमे वर्षे भारतं सौरविद्युन्निर्माणे जापान देशं पृष्ठतः सम्प्रेष्य विश्वस्य तृतीयम् अत्यन्तं बृहत् सौरोत्पादकं राष्ट्रम् अभवत्। त्रयोविंशत्यधिक-द्विसहस्रतमे वर्षे सौरशक्तिः जागतिकनिर्माणाय 5.5% उपायनं प्रादात्। भारतस्य आहत्य विद्युत्पादनायां सौरशक्तेः उपायनं 5.8% पर्यन्तं वर्धितम् इति हर्षं व्यक्तकरोति। त्रयोविंशत्यधिक-द्विसहस्रतमे वर्षे भारतं चीना अमेरिका ब्राजील राष्ट्रानन्तरं चतुर्थं स्थानं प्राप्नोति। सद्यः काले भारतस्य प्रधानी मोदी सौरविद्युत् निर्माणाय यथेष्टं प्रोत्साहक योजनाः प्राकटयत्। श्रोतारः अग्रे सरामः। हिमालय पर्वत श्रेण्यां हर हर महादेवस्य अनुरणनं भक्तगणा पवित्र यात्रा स्थलं केदारनाथ धाम्नि दर्शनाय आगच्छन् अस्ति। हिमालय पर्वत श्रेण्यन्तरे अधुना पुनः हर हर महादेव इति प्रतिध्वनिः श्रूयते। तस्मिन् समये मार्गमध्ये आस्तिकानां विद्धि उक्त स्तोत्र पठनम् अपि आकर्षकम्। देशस्य अत्यन्तं पवित्रेषु स्थलेषु अन्यतमं केदारनाथ भगवतो श्री शिवधाम 40 क्विंटल पुष्पैः अलङ्कृतो भूत्वा शोभायमानम् आसीत्। उत्तराखण्डस्य मुख्यमन्त्री पुष्कर सिंह धामे स्वपत्न्या गीतया सह केदारनाथस्य दर्शनं प्राप्नोत्। बद्रीनाथ धाम अपि भानुवासरे उद्घाटितम् आसीत्। विजय विठ्ठल विद्याशालायाः छात्राणां साधना मैसूरु नगरस्य प्रतिष्ठितायाः विजय विठ्ठल विद्याशालायाः छात्राः 10वीं कक्षा परीक्षायां विशेषसाधनाम् अकुर्वन्। छात्राः प्रथम भारद्वाजः 25 अंकेषु 22 अंकान् प्राप्य मैसूरु मंडले द्वितीयं स्थानं प्राप्नोत्। सुदीप्ता 21 सुदीक्षा 20 सारिका भारद्वाज 17 धात्री गौतम 17 अंकान् प्राप्य यशोभागिनो भवन्। प्रिय श्रोतारः, अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनव वार्ता विश्वाश्व। तावत् मंगलम भवतु। जयतु संस्कृतम, जयतु भारत। साथियों, पहली बार आप इस चैनल को देख रहे होंगे तो सब्सक्राइब करेंगे, बेल आइकन बटन को ऑन करेंगे और आप प्रतिदिन यूं ही सुधर्म सुनेंगे और अपने मित्रों तक भी पहुंचाने का कष्ट करेंगे। आज के लिए इतना ही। नमो नमः।